गणपतये नमः प्रमथपतये नमस्ते गस्तुलंबोदराय एकदंधाय विघ्नविनाशिने शिवसुधाय श्रीवरदमूर्तये नमो नमः। एकदधर्मशिरो ज्योतिते सब्रह्मभूजाय कल्पते असर्वदसुखनेकते असर्वविघ्नैर्नपाध्यते सपञ्चमहापादभूपपादकाः प्रमुच्यते सायं जगदं पापं नाशयति प्रातरति यानो रात्रिगतं पापं नाशयति सायं प्रातः प्रयञ्जानो पापो भवति धर्मार्थकाम्यमोक्षं च विन्दते इदमधर्मशीर्षमशिष्याय न तेजं यो यदि मोहाः दास्यति स पापीयान् भवति सहस्रावर्धनाद्यं यं काममतीते तं दमनेन साधयेत् अनेन गणपतिमभिषिञ्चते सवाक्ये भवति सदुद्यामनस्विद्यावान् भवति इत्यकर्वणवाक्यं ब्रह्माद्याचरणं विद्यात् अभिभेदिगताक्षणेधि यो दूर्वान्मुरैर्यजति तवैश्रवणो भमो भवति यो नाजैर्गजति स यशोवान् भवति समेधावान् भवति यो मोदः सहस्रेण यजति सवाञ्छितफलमवाप्नोति यस्साद्यः समिद्धिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवक्षस्वी भवति सूर्यगृहे महानद्या प्रतिमासन्निधो बाध्यत्वा शुद्धमन्त्रो भवति। महार्जुनाः प्रमुच्यते महादोषाः प्रमुच्यते महापापाः प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति एवं वेदेहेत्युपनिषत्। ॐ शान्ति शान्ति शान्तिः। सकस्रशीर्षा पुरुषः सकस्राक्षः